अथ नवमोऽध्यायः नारद उवाच देव्या निमेषमात्रेण ब्रह्मण पात एव च तस्य पात प्राकृतिक प्रलय परिकीर्तितः तस्य पात प्राकृतिकः प्रलय परिकीर्तितः प्रलये प्राकृते चोक्ता तत्र दृष्टा वसुंधरा जलप्लुतानि विश्वानि सर्वे लीना परात्मनि वसुंधरा तिरोभूता कुत्र वासा च तिष्ठति सृष्टेर्विधान समये साविर्भूता कथं पुनः कथं बभूव साधन्या मान्या सर्वाश्रया जया तस्याश्च जन्म कथनं वद मंगलकारणं। श्रीनारायण उवाच सर्वाधिसृष्टौ सर्वेषां जन्मदेव्या इति श्रुतिः आविर्भावस्तिरो भावः सर्वेषु प्रलयेषु च श्रूयतां वसुधा जन्म सर्वमङ्गलकारणं विघ्ननिघ्नकरं पापनाशनं पुण्यवर्धनम्। अहो केचिद्वदन्तीति मधुकैटभमेधसा बभूव वसुधा धन्या तद्विरुद्धमतः शृणु ऊचत्तुस्तौ पुरा विष्णुं तुष्टौ युद्धेन तेजसा आवां वध्यो न यत्रोर्वीः पातसा संवृतेति च तयोर्जीवनकालेन प्रत्यक्षा साभवत् स्फुटं ततो बभूव मेदश्च मरणानन्तरं तयोः मेदिनीति च विख्यातेत्युक्तमेतन्मतं शृणु जलधौता कृता पूर्वं वर्धिता मेधसायतः कथयामि ते तज्जन्म सार्थकं सर्वमङ्गलं पुरा श्रुतं यच्छ्रुत्युक्तं धर्मवक्त्राच्च पुष्करे महाविराट्शरीरस्य जलस् तस्य चिरं स्फुटं मनो बभूव कालेन सर्वाङ्गव्यापकं ध्रुवं तच्च प्रविष्टं सर्वेषां तल्लोम्नां विवरेषु च कालेन महता पश्चात् बभूव वसुधा मुने प्रत्येकं प्रतिलोम्नां च कोपेषु संस्थिता सदा आविर्भूता तिरोभूता सजला च पुनः पुनः आविर्भूता सृष्टिकाले तज्जलोपर्युपस्थिता प्रलये च तिरोभूता जलस्याभ्यन्तरे स्थिता प्रतिवेश्वेषु वसुधा शैलकाननसंयुता सप्तसागरसंयुक्ता सप्तद्वीपसमन्विता हेमाद्रिमेरुसंयुक्ता ग्रहचन्द्रार्कसंयुता ब्रह्मविष्णो शिवाद्यैश्च सुरैर्लोकैस्तदाज्ञया
पुण्यतीर्थ समायुक्ता पुण्य भारत संयुता कांचनी भूमि संयुक्ता सप्त स्वर्ग समन्विता पाताल सप्तम तदधस तदूर्ध्वं ब्रह्मलोकतः ध्रुवलोकश्च तत्रैव सर्वं विश्वं च तत्र वै एवं सर्वाणि विश्वाणि पृथिव्यां निर्मितानि च नश्वराणि च विश्वाणि सर्वाणि कृत्रिमाणि वै प्रलये प्राकृते चैव ब्रह्मणश्च निपातने महाविराडादिसृष्टौ सृष्टकृष्णेन चात्मना नित्यौ च स्थितिप्रलयौ काष्ठाकालेश्वरैः सह नित्याधिष्ठातृदेवी स वाराहे पूजितासुरैः मुनिभिर्मणुभिर्विप्रैर्गन्धर्वादिभिरेव च विष्णोर्वराहरूपस्य पत्नी सा श्रुतिसम्मता तत्पुत्रो मंगलो ज्ञेयो घटेशो मंगलात्मजः नारद उवाच पूजिताकेन रूपेण वाराहे च सुरैर्महि वाराहे चैव वाराही सर्वै सर्वाश्रया सती मूलप्रकृते सम्भूता पञ्चीकरणमार्गतः तस्या पूजाविधानं चाप्यधवचोर्ध्व मणेकषः मङ्गलं मङ्गलस्यापि जन्म वा संवद प्रभो श्रीनारायण उवाच वाराहे च वराहश्च ब्रह्मणा संस्तुतः पुरा उदधार महीं हत्वा हिरण्याक्षं रसात्तलं जले तां स्थापयामास पद्मपत्रं यथा हृदे तत्रैव निर्ममे ब्रह्मा विश्वं सर्वं मनोहरं दृष्ट्वा तदधिदेवीं च सकामां कामुको हरिः वराहरूपी भगवान् कोटिसूर्यसमप्रभः कृत्वा रतिकलां सर्वां मूर्तिं च सुमनोहरां क्रीडाञ्चकाररहसि दिव्यवर्षमहर्निशम् सुखसंभोगसंस्पर्शान् मूर्च्छां सम्प्रापसुन्दरी विदग्धाय विदग्धेन सङ्गमोति सुखप्रदः विष्णुस्तदङ्गसंश्लेषात् बुबुधेन दिवानिशं वर्षान्ते चेतनां प्राप्य कामी तत्याजकामुकीम्।